श्री गणेशाय नमः। श्री गणपति गुरु पद कमल प्रेम सहित सिरनाय। नवग्रह चालीसा कहत शारद होत सहाय। जय जय रवि शशि सोम बुध, जय गुरु भृगु शनि राज। जयति राहु अरु केतु ग्रह, करहु अनुग्रह आज। प्रथम ही रवि कै नावो माथा, करहु कृपा जनि जानी अनाथा। हे आदित्य दिवाकर भानु, मैं मति मंद महा अज्ञानु। अब निज जन कह हरहु कलेशा, दिनकर द्वादश रूप दिनेशा। नमो भास्कर सूर्य प्रभाकर, अर्क मित्र अघ मोघ क्षमाकर। शशि में अंक रजनी पति स्वामी, चंद्र कला निधि नमो नमामि। राकापति हिमांशु राकेशा, प्रणवत जन तन हरहु कलेशा। सोम इंदु बिदु शांति सुधाकर, शीत रश्मि औषधि निशाकर। तुम्ही शोभित सुंदर बाल महेशा, शरण शरण जन हरहु कलेशा। जय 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 मंगल सुखदाता, लोहित भौमादिक विख्याता। अंगारक कुज रुज रिनहारी, करहु दया यही विनय हमारी। हे महिसुत क्षिति सुत सुख राशि, लोहितांग जय जन अघनाशी। अगम अमंगल अब हर लीजे, सकल मनोरथ पूरन कीजे। जय शशि नंदन बुध महाराजा, करहु सकल जन कह शुभ काजा। दीजे बुद्धि बल सुमति सुजाना, कठिन कष्ट हरि करि कल्याणा। हे तारा सुत रोहिणी नंदन, चंद्र सुवन दुख द्वंद्व निकंदन। पूजहि आस दास कहु स्वामी, प्रणत पाल प्रभु नमो नमामि। जयति जयति जय श्री गुरुदेवा, करूं सदा तुमरी प्रभु सेवा। देवाचार्य तुम देव गुरु ज्ञानी, इंद्र पुरोहित विद्यादानी। वाचस्पति बागीश उदारा, जीव बृहस्पति नाम तुम्हारा। विद्या सिंधु अंगिरा नामा, करूं सकल विधि पूरन कामा। शुक्र देव पद तल जल जाता, दास निरंतर ध्यान लगाता। हे उशना भार्गव भृगुनंदन, दैत्य पुरोहित दुष्ट निकंदन। भृगुकुल भूषण दूषण हारी, हरहु नेष्ट ग्रह करहु सुखारी। तुम्ही द्विजवर दोष सिर ताजा, नर शरीर के तुम ही राजा। जय श्री शनि देव रविनंदन, जय कृष्णो सौरी जगवंदन। पिंगल मंद्र रौद्र यम नामा, वप्र आदि कौनस्त लललामा। वक्र दृष्टि पिप्पल तन साजा, क्षण मह करत रंक क्षण राजा। ललित स्वर्ण पद करत निहाला, हरहु विपत्ति छाया के लाला। जय जय राहु गगन प्रविसिया, तुम ही चंद्र आदित्य ग्रसिया। रवि शशि अरिस्वर भानु धारा, शिखी आदि बहु नाम तुम्हारा। सेहि के तुम निशाचर राजा, अर्धकाय जग राखो लाजा। यदि ग्रह समय पाए हिम आवहु, सदा शांति और सुख उपजावहु। जय श्री केतु कठिन दुख हारी, करहु सुजन हित मंगलकारी। ध्वज युत रुंड रूप विकराला, घोर रौद्र तन अगमन काला। शिखी तारिका ग्रह बलवाना, महाप्रताप न तेज ठिकाना। वाहन मीन महाशुभकारी, दीजे शांति दया और धारी। तीरथ राज प्रयाग सुपासा, बसे राम के सुंदर दासा। ककरा ग्राम ही पुरे तिवारी, दुर्वासाश्रम जन दुखहारी। नवग्रह शांति लिखियो सुख हेतु, जन तन कष्ट उतारन सेतु। जो नित पाठ करे चित लावे, सब सुख भोगी परम पद पावे। धन्य नवग्रह देव प्रभु, महिमा अगम अपार। चित नव मंगल मोद ग्रह, जगत जनन सुख द्वार। ये चालीसा नवो ग्रह, बिरचित सुंदर दास। पढ़त प्रेम सुत बढ़त सुख, सर्वानंद हुलास। श्रीनिवास जगन्नाथ श्री हरे भक्तवत्सल। लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम परपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदर सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुड़ध्वज वैकुंठ निवासिन केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शंख चक्र गदा पद्मधर श्रीवत्स लाछन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधि त्वत्तोऽन्यो न परो देव त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतत् शेषसाक्षिन् मामुद्धरार्थ पतितं त्वाने। श्री गुरुं विठ्ठलानंदं परात्पर जगत्प्रभुं त्रैलोक्यव्यापकं देवं शुद्धमत्यन्त निर्मलं नासाग्रे स्थितं देवमा ब्रह्मस्तंभ संयुक्तमा उन्नातन्तु निभाकरं सूत्रज्ञं विठ्ठलं स्वयं। गंगा यमुनयोर्मध्ये त्रिकुटं रंगमन्दिरं ज्ञानं भीमरथीतीरं स्वदेवं पंढरीपुरं रुक्मिणी शक्तिहस्तेन क्रीडन्तं चललोचनम् आज्ञा ब्रह्मबिलान्तस्थ ज्योतिर्मय स्वरूपकं सहस्रदलपद्मस्थं सर्वाभरणभूषितं सर्वदेवसमुत्पन्न ओमिति ज्योतिरूपकं सम्पर्वतोधर्वस्थं शोणित्रयसहस्रकं स्तंभो मध्यं यथास्थानं कलो वेङ्कटनायकं पीतवस्त्रपरिधानं तुलसीवनमालिनं शङ्खचक्रधरं देवं वरदाभयहस्तकं दर्भपुण्डरमयं देवं चित्राभरणभूषितं रत्नसिंहासनं देवं सुवर्णमुकुटोज्ज्वलं रत्नकिङ्किणीक्यूरं रत्नमण्डपशोभितं पौण्ड्रो च पालिनं रङ्गं यदूनां कुलदीपकं देवारि दैत्यदर्पगणं सर्वलोकैकनायकम् ॐ नमः शान्तरूपाय सर्वलोकैकसिद्धये सर्वदेवस्वरूपाय सर्वयन्त्रस्वरूपिणे सर्वतन्त्रस्वरूपाय विठ्ठलाय नमो नमः। परममन्त्रप्राणाशाय परमयन्त्रनिवारिणे परतन्त्रविनाशाय विठ्ठलाय नमो नमः। ॐ देवानां कार्यसिद्ध्यर्थं सभास्थं समुद्भवं श्रीनरसिंहं महावीरं नमामि ऋन्मुक्तये। लक्ष्म्यालिङ्गित वामाङ्गं भक्तानां भयप्रदं श्रीनरसिंहं महावीरं नमामि ऋन्मुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वर विदारणं श्रीनरसिंहं महावीरं नमामि ऋन्मुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजं विनाशनं श्रीनरसिंहं महावीरं नमामि ऋन्मुक्तये। अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनरसिंहं महावीरं नमामि ऋन्मुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनरसिंहं महावीरं नमामि ऋन्मुक्तये। कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनरसिंहं महावीरं नमामि ऋन्मुक्तये। वेदान्त वैद्यं यज्ञेशं ब्रह्मरुद्रादि संस्तुतं श्री नरसिंह महावीरं नमामि ऋन्मुक्तये। इदं यो पठते नित्यं ऋन्मोचक संज्ञकम् अनन्नी जायते सद्यो धनं शीघ्रमवाप्नुयात्। विशिष्ट रोगौषध भावात् रोग प्रजाभाव विधान वीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूष पाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध साङ्गाङ्गवेद विद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्यन गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानाम् आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज परियाप्य याप्यान् साध्यमयान् सिद्ध सुयोग सङ्गः निघ्नन्तं व्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। कञ्जात पत्रायतलोचनाय कर्णावतंसोज्ज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय। विद्युन्निभाम्बुजसुविग्रहाय विद्याधरे संस्तुतसद्गुणाय वीरावताराय विरोधिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय। संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वा पहरायुधाय सुग्रीवमित्राय सुरारिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय। पीताम्बरालङ्कृतमध्यकाय पितामहेन्द्रामरवन्दिताय पित्रे सभक्तस्य जनस्य मात्रे नमोऽस्तु रामाय सलक्ष्मणाय। नमो नमस्ते किल पूजिताय। नमो नमश्चन्द्रनिबाननाय। नमो नमस्ते रघुवंशजाय। नमोऽस्तु रामाय सलक्ष्मणाय। इमानि पंचरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम्। अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मधुराधिपतेरखिलं मधुरं। वचनं मधुरं चरितं मधुरं वसनं मधुरं वलितं मधुरं चलितं मधुरं भ्रमितं मधुरं मधुराधिपतेरखिलं मधुरं। वेणुर्मधुरो रेणुर्मधुरा पाणिर्मधुरा पादो मधुरा नृत्यं मधुरं सख्यं मधुरं मधुराधिपतेरखिलं मधुरं। गीतं मधुरं पीतं मधुरं भुक्तं मधुरं सुप्तं मधुरं रूपं मधुरं तिलकं मधुरं मधुराधिपतेरखिलं मधुरं। कर्णं मधुरं तरणं मधुरं हरणं मधुरं रमणं मधुरं वमितं मधुरं शमितं मधुरं मधुराधिपतेरखिलं मधुरं। गुञ्जा मधुरा माला मधुरा यमुना मधुरा वीची मधुरा सलिलं मधुरं कमलं मधुरं मधुराधिपतेरखिलं मधुरं। गोपी मधुरा लीला मधुरा युक्तं मधुरं मुक्तं मधुरं दृष्टं मधुरं शिष्टं मधुरं मधुराधिपतेरखिलं मधुरं। गोपा मधुरा गावो मधुरा यष्टिर्मधुरा सृष्टिर्मधुरा दलितं मधुरं फलितं मधुरं मधुराधिपतेरखिलं मधुरं मधुराधिपतेरखिलं मधुरम्।